Welcome to learning the Bhagavad Gita, chapter 3, verse number 15 through 28. Gita Dhyan Vandan. Om Partaya Pratibodhitam Bhagavata Narayane Swayam Vyasena Gatita Purana Munina Madhye Mahabharatam Advaitamrutavarshiniಂ Bhagavatim Ashtadasadhyayini Mambatvam Anusandadami Bhagavad Gite Bhave Dvaishinam Yam Brahma Varunendra Rudra Maruta Stunvanti Divetave Vedai Sangapada Pramopanishadai Gayantiyam Samaga Dhyanavastita Dadgatena Manasa Pashyantiyam Yogino Yashyantam Navidu Suragana Devayatas May Namaha. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Chapter 3, verse number 15. Karma Brahmodbhavam Viddhi. Karma Brahmodbhavam Viddhi. Karma Brahmodbhavam Viddhi. Brahmakshara Samudbhavam. Brahmakshara Samudbhavam. Brahmakshara Samudbhavam. Karma Brahmodbhavam Viddhi. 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 Brahmakshara Samudbhavam. Tasmat Sarvagatam Brahma. Tasmat Sarvagatam Brahma. Tasmat Sarvagatam Brahma. Nityam Yagne Pratishtitam. Nityam Yagne Pratishtitam. Nityam Yagne Pratishtitam. Tasmat Sarvagatam Brahma. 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 Nityam Yagne Pratishtitam.
तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। वर्स नंबर 16। एवं प्रवर्तितं चक्रम्। एवं प्रवर्तितं चक्रम्। एवं प्रवर्तितं चक्रम् नानुवर्तयतीह यः। नानुवर्तयतीह यः। नानुवर्तयतीह यः। एवं प्रवर्तितं चक्रम् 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 नानुवर्तयतीह यः। अदायुरिन्द्रियारामो। अदायुरिन्द्रियारामो। अगायुरिन्द्रियारामो। मोघं पार्थ सजीवति। मोघं पार्थ सजीवति। मोघं पार्थ सजीवति। अगायुरिन्द्रियारामो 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 मोघं पार्थ सजीवति। एवं प्रवर्तितं चक्रम् नानुवर्तयतीह यः। अगायुरिन्द्रियारामो मोघं पार्थ सजीवति। एवं प्रवर्तितं चक्रम् नानुवर्तयतीह यः। अगायुरिन्द्रियारामो मोघं पार्थ सजीवति। एवं प्रवर्तितं चक्रम् नानुवर्तयतीह यः। अगायुरिन्द्रियारामो मोघं पार्थ सजीवति। एवं प्रवर्तितं चक्रम् नानुवर्तयतीह यः। अगायुरिन्द्रियारामो मोघं पार्थ सजीवति। वर्स नंबर 17। यस्त्वात्मा रतिरेव स्याद। यस्त्वात्मा रतिरेव स्याद। यस्त्वात्मा रतिरेव स्याद। यस्त्वात्मा रतिरेव स्याद। आत्मतृप्तश्च मानवः।
आत्मतृप्तश्च मानवः आत्मतृप्तश्च मानवः आत्मतृप्तश्च मानवः यस्त्वात्मरतिरेव स्याद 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 आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः आत्मन्येव च सन्तुष्टः आत्मन्येव च सन्तुष्टः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते तस्य कार्यं न विद्यते तस्य कार्यं न विद्यते आत्मन्येव च सन्तुष्टः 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 तस्य कार्यं न विद्यते यस्त्वात्मरतिरेव स्याद आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते यस्त्वात्मरतिरेव स्याद आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते यस्त्वात्मरतिरेव स्याद आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते यस्त्वात्मरतिरेव स्याद आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते। Verse number 18. नैव तस्य कृतेनार्थो नैव तस्य कृतेनार्थो नैव तस्य कृतेनार्थो न कृते नेह कश्चन न कृते नेह कश्चन न कृते नेह कश्चन नैव तस्य कृतेनार्थो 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 न कृते नेह कश्चन न चास्य सर्वभूतेषु न चास्य सर्वभूतेषु न चास्य सर्वभूतेषु न चास्य सर्वभूतेषु कश्चिदर्थ व्यपाश्रयः कश्चिदर्थ व्यपाश्रयः कश्चिदर्थ व्यपाश्रयः न चास्य सर्वभूतेषु कश्चिदर्थ व्यपाश्रयः न चास्य सर्वभूतेषु कश्चिदर्थ व्यपाश्रयः न चास्य सर्वभूतेषु कश्चिदर्थ व्यपाश्रयः
न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः नैव तस्य कृतेनार्थो न कृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः नैव तस्य कृतेनार्थो न कृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः नैव तस्य कृतेनार्थो न कृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः नैव तस्य कृतेनार्थो न कृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः. Verse number 19. तस्मादसक्तः सततम् तस्मादसक्तः सततम् तस्मादसक्तः सततम् तस्मादसक्तः सततम् कार्यं कर्म समाचर कार्यं कर्म समाचर तस्मादसक्तः सततम् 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 कार्यं कर्म समाचर तस्मात्सक्तः सततम् कार्यं कर्म समाचर तस्मात्सक्तः सततम् कार्यं कर्म समाचर तस्मात्सक्तः सततम् कार्यं कर्म समाचर असक्तो याचरन् कर्म असक्तो याचरन् कर्म असक्तो याचरन् कर्म असक्तो याचरन् कर्म परमाप्नोति पुरुषः परमाप्नोति पुरुषः परमाप्नोति पुरुषः परमाप्नोति पुरुषः असक्तो याचरन् कर्म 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 परमाप्नोति पुरुषः तस्मात् सक्तः सततम् कार्यं कर्म समाचर असक्तो याचरन् कर्म परमाप्नोति पुरुषः तस्मात् सक्तः सततम् कार्यं कर्म समाचर असक्तो याचरन् कर्म परमाप्नोति पुरुषः तस्मात् सक्तः सततम् कार्यं कर्म समाचर असक्तो याचरन् कर्म परमाप्नोति पुरुषः तस्मात् सक्तः सततम् कार्यं कर्म समाचर असक्तो याचरन् कर्म परमाप्नोति पुरुषः. Verse number 20. कर्मणैहि संसिद्धिं कर्मणैहि
संसिद्धिम, कर्मणैव हि संसिद्धिम, कर्मणैव हि संसिद्धिम आस्तिता जनकादयः, आस्तिता जनकादयः, आस्तिता जनकादयः, आस्तिता जनकादयः कर्मणैव हि संसिद्धिम आस्तिता जनकादयः, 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 कर्मणैव हि संसिद्धिम आस्तिता जनकादयः लोक संग्रह मेवापि, लोक संग्रह मेवापि, लोक संग्रह मेवापि, लोक संग्रह मेवापि संपश्यन् कर्तुमर्हसि, संपश्यन् कर्तुमर्हसि, संपश्यन् कर्तुमर्हसि लोक संग्रह मेवापि संपश्यन् कर्तुमर्हसि, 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 लोक संग्रह मेवापि संपश्यन् कर्तुमर्हसि कर्मणैव हि संसिद्धिम आस्तिता जनकादयः, लोक संग्रह मेवापि संपश्यन् कर्तुमर्हसि, कर्मणैव हि संसिद्धिम आस्तिता जनकादयः, लोक संग्रह मेवापि संपश्यन् कर्तुमर्हसि, कर्मणैव हि संसिद्धिम आस्तिता जनकादयः, लोक संग्रह मेवापि संपश्यन् कर्तुमर्हसि, कर्मणैव हि संसिद्धिम आस्तिता जनकादयः, लोक संग्रह मेवापि संपश्यन् कर्तुमर्हसि। वर्स नंबर 21 यद्यत् आचरति श्रेष्ठस्, यद्यत् आचरति श्रेष्ठस्, यद्यत् आचरति श्रेष्ठस्, यद्यत् आचरति श्रेष्ठस् तत्तद्देवेतरो जनाः, तत्तद्देवेतरो जनाः, तत्तद्देवेतरो जनाः यद्यत् आचरति श्रेष्ठस् तत्तद्देवेतरो जनाः, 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 यद्यत् आचरति श्रेष्ठस् तत्तद्देवेतरो जनाः सयत् प्रमाणं कुरुते, सयत् प्रमाणं कुरुते, सयत् प्रमाणं कुरुते, सयत् प्रमाणं कुरुते लोकस्तदनुवर्तते, लोकस्तदनुवर्तते, लोकस्तदनुवर्तते,
लोकस्तदनु वर्तते। सयत् प्रमाणं कुरुते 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 लोकस्तदनु वर्तते। यद्यत् आचरति श्रेष्ठस् तत्तद्देवेतरो जनः। सयत् प्रमाणं कुरुते लोकस्तदनु वर्तते। यद्यत् आचरति श्रेष्ठस् तत्तद्देवेतरो जनः। सयत् प्रमाणं कुरुते लोकस्तदनु वर्तते। यद्यत् आचरति श्रेष्ठस् तत्तद्देवेतरो जनः। सयत् प्रमाणं कुरुते लोकस्तदनु वर्तते। यद्यत् आचरति श्रेष्ठस् तत्तद्देवेतरो जनः। सयत् प्रमाणं कुरुते लोकस्तदनु वर्तते। वर्स नंबर 22। न मे पार्थास्ति कर्तव्यम्। न मे पार्थास्ति कर्तव्यम्। न मे पार्थास्ति कर्तव्यम्। न मे पार्थास्ति कर्तव्यम्। त्रिषु लोकेषु किंचन। त्रिषु लोकेषु किंचन। त्रिषु लोकेषु किंचन। त्रिषु लोकेषु किंचन। न मे पार्थास्ति कर्तव्यम्। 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 त्रिषु लोकेषु किंचन। नानवाप्तमवाप्तव्यम्। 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 वर्त एव च कर्मणि। वर्त एव च कर्मणि। वर्त एव च कर्मणि। वर्त एव च कर्मणि। नानवाप्तमवाप्तव्यम्। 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 वर्त एव च कर्मणि। न मे पार्थास्ति कर्तव्यम्। त्रिषु लोकेषु किंचन। नानवाप्तमवाप्तव्यम्। वर्त एव च कर्मणि। न मे पार्थास्ति कर्तव्यम्। त्रिषु लोकेषु किंचन। नानवाप्तमवाप्तव्यम्। वर्त एव च कर्मणि। न मे पार्थास्ति कर्तव्यम्। त्रिषु लोकेषु किंचन। नानवाप्तमवाप्तव्यम्। वर्त एव च कर्मणि। न मे पार्थास्ति कर्तव्यम्। त्रिषु लोकेषु किंचन। नानवाप्तमवाप्तव्यम्। वर्त एव च कर्मणि। वर्स नंबर 23। यदि ह्यहं न वर्तेयम्। यदि ह्यहं न वर्तेयम्। यदि ह्यहं न वर्तेयम्। जातु कर्मण्यतन्द्रितः। जातु कर्मण्यतन्द्रितः। जातु कर्मण्यतन्द्रितः।
जातु कर्मण्य तंद्रितः यदि यम न वर्तेयम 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 जातु कर्मण्य तंद्रितः मम वर्तमानुवर्तन्ते मम वर्तमानुवर्तन्ते मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः मम वर्तमानुवर्तन्ते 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 मनुष्याः पार्थ सर्वशः यदि यहम न वर्तेयम जातु कर्मण्य तंद्रितः मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः यदि यहम न वर्तेयम जातु कर्मण्य तंद्रितः मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः यदि यहम न वर्तेयम जातु कर्मण्य तंद्रितः मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः यदि यहम न वर्तेयम जातु कर्मण्य तंद्रितः मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः वर्स नंबर 24 उत्सीदेयुरिमे लोकान उत्सीदेयुरिमे लोका उत्सीदेयुरिमे लोका उत्सीदेयुरिमे लोका उत्सीदेयुरिमे लोका न कुर्याम कर्म चेदहम न कुर्याम कर्म चेदहम न कुर्याम कर्म चेदहम न कुर्याम कर्म चेदहम उत्सीदेयुरिमे लोका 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 न कुर्याम कर्म चेदहम शंकरस्य च कर्तास्याम शंकरस्य च कर्तास्याम शंकरस्य च कर्तास्याम शंकरस्य च कर्तास्याम
उपहन्यामिमः प्रजाः उपहन्यामिमः प्रजाः उपहन्यामिमः प्रजाः उपहन्यामिमः प्रजाः शंकरस्य च कर्ता श्याम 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 उपहन्यामिमः प्रजाः उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम् शंकरस्य च कर्ता श्याम उपहन्यामिमः प्रजाः उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम् शंकरस्य च कर्ता श्याम उपहन्यामिमः प्रजाः उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम् शंकरस्य च कर्ता श्याम उपहन्यामिमः प्रजाः उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम् शंकरस्य च कर्ता श्याम उपहन्यामिमः प्रजाः। वर्ष नंबर 25। सक्ताः कर्मण्य विद्वांसो सक्ताः कर्मण्य विद्वांसो सक्ताः कर्मण्य विद्वांसो सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत यथा कुर्वन्ति भारत यथा कुर्वन्ति भारत सक्ताः कर्मण्य विद्वांसो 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 यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा सक्तस् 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 चिकीर्षुर्लोक संग्रहम् चिकीर्षुर्लोक संग्रहम् चिकीर्षुर्लोक संग्रहम् चिकीर्षुर्लोक संग्रहम् कुर्याद् विद्वांस तथा सक्तस् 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 चिकीर्षुर्लोक संग्रहम् सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत
कुर्याद् विद्वां तथा सक्तस् चिकीर्षुर्लोक संग्रहम् सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वां तथा सक्तस् चिकीर्षुर्लोक संग्रहम् सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वां तथा सक्तस् चिकीर्षुर्लोक संग्रहम् सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वां तथा सक्तस् चिकीर्षुर्लोक संग्रहम्। वर्स नंबर 26। न बुद्धिभेदं जनयेद न बुद्धिभेदं जनयेद न बुद्धिभेदं जनयेद न बुद्धिभेदं जनयेद अज्ञानां कर्म संगिनाम् अज्ञानां कर्म संगिनाम् अज्ञानां कर्म संगिनाम् अज्ञानां कर्म संगिनाम् न बुद्धिभेदं जनयेद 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 अज्ञानां कर्म संगिनाम् जो सयेत सर्वकर्माणि जो सयेत सर्वकर्माणि जो सयेत सर्वकर्माणि जो सयेत सर्वकर्माणि विद्वान् युक्तः समाचरन् विद्वान् युक्तः समाचरन् विद्वान् युक्तः समाचरन् विद्वान् युक्तः समाचरन् जो सयेत सर्वकर्माणि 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 विद्वान् युक्तः समाचरन् न बुद्धिभेदं जनयेत अज्ञानां कर्म संगिनाम् जो सयेत सर्वकर्माणि विद्वान् युक्तः समाचरन् न बुद्धिभेदं जनयेत अज्ञानां कर्म संगिनाम् जो सयेत सर्वकर्माणि विद्वान् युक्तः समाचरन् न बुद्धिभेदं जनयेत अज्ञानां कर्म संगिनाम् जो सयेत सर्वकर्माणि विद्वान् युक्तः समाचरन् न बुद्धिभेदं जनयेत अज्ञानां कर्म संगिनाम् जो सयेत सर्वकर्माणि विद्वान् युक्तः समाचरन्। वर्स नंबर 27। प्रकृतेः क्रियमाणानि प्रकृतेः क्रियमाणानि प्रकृतेः क्रियमाणानि प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः गुणैः कर्माणि सर्वशः गुणैः कर्माणि सर्वशः गुणैः कर्माणि सर्वशः प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः प्रकृतेः क्रियमाणानि
गुणैकर्माणि सर्वशः प्रकृतेः क्रियमाणानि गुणैकर्माणि सर्वशः प्रकृतेः क्रियमाणानि गुणैकर्माणि सर्वशः प्रकृतेः क्रियमाणानि गुणैकर्माणि सर्वशः प्रकृतेः क्रियमाणानि गुणैकर्माणि सर्वशः प्रकृतेः क्रियमाणानि गुणैकर्माणि सर्वशः प्रकृतेः क्रियमाणानि गुणैकर्माणि सर्वशः प्रकृतेः क्रियमाणानि गुणैकर्माणि सर्वशः अहंकार विमूढ़ात्मा अहंकार विमूढ़ात्मा अहंकार विमूढ़ात्मा अहंकार विमूढ़ात्मा कर्ताहमिति मन्यते कर्ताहमिति मन्यते कर्ताहमिति मन्यते कर्ताहमिति मन्यते अहंकार विमूढ़ात्मा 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 कर्ताहमिति मन्यते प्रकृतेः क्रियमाणानि गुणैकर्माणि सर्वशः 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 अहंकार विमूढ़ात्मा कर्ताहमिति मन्यते। Verse number 28. तत्त्ववित्तु महाबाहो तत्त्ववित्तु महाबाहो तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणकर्म विभागयोः गुणकर्म विभागयोः गुणकर्म विभागयोः तत्त्ववित्तु महाबाहो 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 गुणकर्म विभागयोः गुणागुणेषु वर्तन्त गुणागुणेषु वर्तन्त गुणागुणेषु वर्तन्त गुणागुणेषु वर्तन्त इति मत्वा न सज्जते इति मत्वा न सज्जते इति मत्वा न सज्जते इति मत्वा न सज्जते गुणागुणेषु वर्तन्त इति मत्वा न सज्जते गुणागुणेषु वर्तन्त इति मत्वा न सज्जते गुणागुणेषु वर्तन्त इति मत्वा न सज्जते
गुणागुणेषु वर्तन्त इति मत्वा न सज्जते। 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 तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे।